श्रीमद वाल्मीकि रामायण अः uh, सुंदरकांडम षट पंचाश ततस्तु शिमशपा मूले जानकीं पर्यवस्थिता अभिवाद्या ब्रवी दृष्ट पशा ततस्तम प्रस्तितम सीता विक्षमाना फुनफ फुनह बर्तुस्नेहान विता वाक्यम हनुमन मत मबाशत हनुमन तम बाशत यदि त्वम मन्य सेतात देशे विश्रांत श्वोग मम वैचाल वैचाल पब पब अपभाग्यया तो सनिध्यतव वानर शोकस्य अप्रमेयस्य मुहूर्तं स्याद पिक्षयः गते हि हरिशार्दूल पुनः सम्प्राप्तये सम्प्राप्तये प्राणेष्वपि न विश्वासो मम वानरपुङ्गव अदर्शनं च ते वीर भूयो मां धारयिष्यति दुःखात् दुःखतरं प्राप्तां दुर्मनशोकर्षिताम् यम् च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहत्सु सहायेषु हर्यृक्षेषु महाबलः कथं नु खलु सन्तरिष्यन्ति सागरम् तानि हर्युक्षसैन्यानि तौ वा त्रयानामेव भूतानां सागरस्यापि लंघने शक्ति यस्य तव वा मारुतस्य वा तदत्र कार्य निर्बंधे समुत्पन्ने दुरासने किं पश्यसि समाधानं त्वं हि कार्य विशारदः कामयस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरज्ञः यशस्यस्ते बलोदयः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्धनः माम् नयेद्यतिकाकुस्त तस् सदृश भवता तक्रा मनुप महात्म्या तथा तहित वाक्यम प्रश्रित हेत हेतु संहित निशम्य वीरो वाक्यमुतरम्रवीद देवी हृक्षसैन ईश्वर

ीरौ नरवरौ नर सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विदयिष्य विधमिष्यतः सगनं राक्षसं हत्वा न चिराद्र द्रधुनन्दनः द्र, द्र, ोहे स्वां पुरीं प्रति यास्यति समाश्वसि हि भद्रं ते भव त्वं कालकाङ्क्षिणि क्षिप्रं द्रक्ष्यसि रामेण निहतं रावणं रणे निहते राक्षसेन्द्रे च सपुत्रा सपुत्र मात् आत्म मात्यबान्धवे सपुत्रा मात्यबान्धवे तम समेश्य सिरा क्षिप्रमेश्यति का कुछ तो हर रुक्ष यु, यस्ते युद्धिविनिरजित्य शुकम् व्यपनाइश्यति ये वमाश्वास्य वैदेहि मनुमान मारुतात्मजह गमनायमतिम कृत्वा वैदेहि मब्यवादयंत राक्षसा राक्षसान् प्रवरान् हत्वा नाम विश्रा च्वास्य च वैदेहीं दर्शयित्वा परं बलं नगरीमाकुलां कृत्वा वञ्चयित्वा च रावणं दर्शयित्वा बलं घोरं वैदेहीमभिवाद्य च प्रतिगन्तुं मनच्छ मनश्चक्रे पुनर्मध्येन सागरं तत स कपिशादूल स्वामि सन्दर्शनोत्मु सन्दर्शनोत्सुकः आरुरोहगिरे श्रेष्ठम् अरिष्टमरि मर्दनः तुङ्गपद्मकजुष्टाभिर्ना नीलाभिर्वनराजिभिः

तोयै तोयौ दनिश्व तोयै गणिश्वनै मन्त्रै मप्राप्रदितमिव सर्वतः प्रगीतमिव विस्पष्टं नानाप्रश्रवणस्वनैहि देवदारुबिरुद्र रुद्र रुद्दुरै रुद्दतैः

जृम्बमानामि वा काशे शिखरैरभ्रमालिभिः कूटैश्च बहुधा कीर्णं शोभितं बहु कन्दरैः सालतालो सालतालैश्च कर्णैश्च वंशैश्च बहुविर्वृतं लता विततैः पुष्पव पुष्पवद्भिरलं कृतं नाना मृगगणैः कीर्णं धातु निष्यन्तभूषितं बहु महर्षि यक्षगन्धर्वं किन्नरो सेवितं लतापादपसंवादं सिंहाधिष्ठितकन्दरं व्याघ्रादिभिः स्वादुर्मूलफलद्रुमरोहानिलसुप्त पलग, निल, सुतः पर्वतं प्लव गोतमः प्लव गौतमः रामदर्शन शीघ्रेण प्रहर्षेणाभिचोदितः तेन पादत, पादतलक्रान्ता रम्येषु गिरिसानुषु सगोषा समशीयन्त शिला शूर्णि कृतात् स कृतास्ततः स तमारुह्य शैलेन्द्रं व्यवर्धय व्यवर्धत महाकपिः दक्षिणादुत्तरं पार पार्थियल्लव नाम्बस् नाभ्यसः अधिरुह्य ततो वीरः पर्वतं धवनात्मजः पवनात्मजः सागरं भीमं भीमो रगणि सेवितं समारुत इवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिषार्दूलो दक्षिणादुत्तरां दिशं सतदा पीड पीडितस्तेन कपिना पर्वतोत्तमः रसविधैर्भूतैः प्रविशद वसुधा तलम कंपमानैश्य शिखरे पदद्भिरपी च द्रुमैः तरुयोर तरुयोर वेगोत मतिताः पादपाः पुष्पशालिनः निपेतु भूतले भग्ना पीडितानां महौजसां सिंहानां निनदोभि

अतिप्रमाणा बलिनो दीप्तजिह्वा महा महाविशाः निपीडितशिरो ग्रीवा व्यवेष्टन्त महाहय किन्नरो रगगन्धर्व यक्ष विद्याधरास्था पीड़ित तम नगवर त्यक्वा गगन आस्थिता सच भूमिधर श्रीमा बलिना तेन पीड़िता शिखरोदग्रह प्रविवेश रतल दश दश त्रिशगो त्रिशद्योजन श्रितः धरण्यां समतां यातः स बभूव धराधरः लिलङ्गयिषुभीमं सलीलं लवनार्णवं कल्लोलास् फालवेलान्तम् उत् वपातर नभो भोहरि ही इत्याशे श्रीमद् रामा वाल्मीकिये आदि काव्ये सुंदर कांडे षष्पञ्चाशह सर्गह।